हरिओम नमो नमः जय श्री राम वंदे मातरम। दृढ़ बीजम पेरुफलम आम्रलम। एका स्थालिका अस्ति, स्थालिकायां दृढ़ बीजानि सन्ति। स्थालिकायां अनेकानि दृढ़ बीजानि सन्ति। कति दृढ़ बीजानि सन्ति अहम गणयामि वदामि च। एकं दृढ़ बीजं, द्वे दृढ़ बीजे, त्रीणि दृढ़ बीजानि, चत्वारि दृढ़ बीजानि, पंच दृढ़ बीजानि, षट् दृढ़ बीजानि, सप्त, अष्ट, नव, दश दृढ़ बीजानि, एकादश दृढ़ बीजानि, द्वादश दृढ़ बीजानि, सर्वाणि दृढ़ बीजानि आहत्य द्वादश दृढ़ बीजानि फलानि सन्ति। एकस्यां स्थालिकायां सर्वाणि द्वादश दृढ़ बीजानि स्थापितानि सन्ति। अहम् अद्यत्वे दृढ़ बीजं न खादामि। अहम् शीतर्तौ यत् फलति दृढ़ बीजं तदेव खादामि। अद्यत्वे यत् फलति दृढ़ बीजं तस्मिन् क्रिमयः भवन्ति, एतदर्थम् अहम् न खादामि। यद्यपि दृढ़ बीजं अपि मह्यम् अतीव रोचते, खादामि अपि, एवमेव सेवफलम् अपि अहम् खादामि। परन्तु इदानीं सेवफलं खादामि, दृढ़ बीजं केवलं जिघ्रामि। अहम् एकं पदं गायामि आनन्दपूर्वकं, यत् सेवफलं खादाम्यहं दृढ़बीजं जिघ्राम्यहं, सेवफलं खादामि हो दृढ़बीजं जिघ्राम्यहं। सेवफलेषु इदानीमपि क्रिमिः न भवति, एतदर्थं सेवफलं तु खादामि एव। परन्तु दृढ़बीजे तु क्रिमयः भवन्ति, एतदर्थं न खादामि, परन्तु जिघ्रामि किमर्थम्। दृढ़बीजस्य सुगन्धिः मह्यम् अतीव रोचते, यतोहि एतस्य सुगन्धिं प्राप्य अहं पूर्वमाध्यमिकविद्यालयस्य समयं स्मरामि। विद्यालयस्य मार्गे एकं दृढ़बीजस्य उपवनम् आसीत्। वयं दृढ़बीजस्य लोभे एव उपवनतः विद्यालयम् अगच्छाम। परन्तु एवमेव निःशुल्कं कोऽपि कस्मैचिदपि किमपि न ददाति, अतः वयं निःशुल्कं नित्यम् आनन्दपूर्वकं दृढ़बीजस्य सुगन्धिम् एव प्राप्तवन्तः। एकं वाक्यं वदानि, वयं यदा कदा चोरयित्वा दृढ़बीजानि खादितवन्तः। एवं यदा कदा कृत्वा वयं बहुवारं चोरयित्वा दृढ़बीजानि खादितवन्तः। अधुना तु चोरी आवश्यकी नास्ति, यतोहि मम गृहस्य अङ्गणे एव इदानीं दृढ़बीजस्य एकः वृक्षः अस्ति। तस्मिन् वृक्षे बहूनि दृढ़बीजानि भवन्ति। अत्र चित्रेषु यानि दृढ़बीजानि दृश्यन्ते, तानि दृढ़बीजानि मम गेहस्य दृढ़बीजस्य वृक्षस्य एव सन्ति। मम गेहस्य अङ्गणे स्थितः दृढ़बीजस्य पादपः प्रथमवारं शीतर्तौ अफलत्। तदा अहं दृढ़बीजं भर्जितं खादामि स्म। भर्जितं दृढ़बीजम् अतीव स्वादिष्टं वर्तते। केचन जनाः भर्जितस्य दृढ़बीजस्य अवलेह निर्माणं कृत्वा खादन्ति, परन्तु अहं तु भर्जितं दृढ़बीजं भोजनेन सह एवमेव खादामि स्म। मह्यं तु अतीव अरोचते। परन्तु एकवारं द्विवारम् एवं शीतर्तौ अफलत्, पुनः दृढ़बीजं फलति एव न। एकं वर्षे एवमेव ग्रीष्मर्तौ वर्षर्तौ एव फलति, शीतर्तौ अपि फलति, परन्तु दृढ़बीजानां संख्या गणनीया भवति। अद्यत्वे तु गणना न कर्तुं शक्यते,
बहूनि द्रव्यजानि यदा दृढबीजस्य सुगन्धिः आयाति तदा तु मनः खादितुं इच्छते। सम्भाषणं तु अधिकं जातं, अधुना दृढबीजस्य शब्दरूपाणि वदामि। दृढबीजम् अकारान्त नपुंसकलिङ्गशब्दः अस्ति। पुष्पवत् अस्य शब्दरूपाणि भवन्ति। श्रावयामि। दृढबीजं, दृढबीजे, दृढबीजानि, दृढबीजं, दृढबीजे, दृढबीजानि, दृढबीजेन, दृढबीजाभ्यां, दृढबीजैः, दृढबीजाय, दृढबीजाभ्यां, दृढबीजेभ्यः, दृढबीजात्, दृढबीजाभ्यां, दृढबीजेभ्यः, दृढबीजस्य, दृढबीजयोः, दृढबीजानां, दृढबीजे, दृढबीजयोः, दृढबीजेषु। हे दृढबीज, हे दृढबीजे, हे दृढबीजानि। दृढबीजस्य विषये भवतः भवत्याः काय स्मृतिः अस्ति? लिखतु, वदतु, मम पार्श्वे च प्रेषयतु। नमो नमः। जयतु संस्कृतं, जयतु भारतम्।